గోవింద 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 గోవింద. కటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. యస్య నిష్పసితం వేద యో వేదేభ్యోఖిలం జగత్ నిర్మమే తమహం వందే విద్యాతీర్థమహేశ్వరం. తిరుమల తిరుపతి దేవస్థానంలో ప్రతినిత్యము శ్రీవారి సన్నిధానం నుండి మనం వేదపారాయణం నిర్వహించుకుంటున్నాము. దానిలో భాగంగా కృష్ణ యజుర్వేద క్రమపారాయణం ప్రస్తుతం జరుగుతున్నది. ఈరోజు నాలుగవ కాండలో ఆరవ ప్రశ్న పారాయణం చేసుకోవాలి. ఈ పారాయణ శ్రవణం వల్ల లోకంలో ప్రజలందరూ కూడా ఆయురారోగ్య ఐశ్వర్యాలతో ఉండాలని స్వామివారికి ప్రార్థన చేస్తూ ఈరోజు ఈ పారాయణం ప్రారంభించుకుంటున్నాం. శ్రీ గురుభ్యో నమః. హరి ఓం. యదక్రందః ప్రథమం ప్రథమం జాయమానః జాయమాన ఉద్యన్ ఉద్యన్ సముద్రాత్ నిత్యుదయన్ సముద్రాదుతా वा పురీషాత్ పురీషాదితి పురీషాత్ శ్యేనస్య పక్షాత్ పక్షా హరిణస్య హరిణస్య బాహూ బాహూ ఉపస్తుత్యం బాహూ ఇతి బాహూ ఉపస్తుత్యం మహీ ఉపస్తుత్యమిత్యుపాస్తుత్యం మహి జాతం జాతం తే తే అర్వన్ అర్వన్నిత్యర్వన్ తేన దత్తం దత్తం త్రితః ఏనం తేన వాయునగ్ వాయునగింద్రః ఇంద్ర ఏణం ఏనం ప్రథమః ప్రథమో అధి అతిష్టత్ అతిష్టదిత్యతిష్టత్ గంధర్వో అస్య అస్య రశనా రశనామగృభ్ణాత్ గృహ్ణాత్ సూరాత్ సూరాదశ్వం అశ్వం వసవః వసవో నిః నిరతష్ట అతష్టేత్యతష్ట అసి యమః యమో అసి అస్యాదిత్యః ఆదిత్యో అర్వన్ అర్వన్నసి అసి త్రితః త్రితో గుహ్యేన గుహ్యేన వ్రతేన వ్రతేనేతి వ్రతేన అసి సోమేన సోమేన సమయా మయా విపృక్తః విపృక్త ఆహుః విపృక్త ఇతి విపృక్తః ఆహుస్తే తే త్రీణి త్రీణి దివి బంధనాని బంధనానీతి బంధనాని త్రీణి తే ఆహుః ఆహుర్దివి దివి బంధనాని బంధనాని త్రీణి త్రీణ్యప్సు అప్సు త్రీణి అప్స్విత్యపూసు త్రీణ్యంతః అంతః సముద్రే సముద్ర ఇతి సముద్రే దేవా ఇవ మే మే వరుణః వరుణశ్ఛంసి శంస్యర్వన్ అర్వను యత్ర తే ఆహుః ఆహుః పరమం పరమం జనిత్రం జనిత్రమితి జనిత్రం ఇమా తే వాజన్ వాజిన్నవమార్జనాని అవమార్జనాని మా మార్జనానీత్యవమార్జనాని ఇమా శఫానా శఫానాగుం సనితుః సనితుర్నిధానా నిధానేతి నిధానా త్రాతే భద్రాः భద్రారశనాः రశనా అపశ్యం అపశ్యమృతస్య మృతస్య యాः యా అభిరక్షन्ति అభిరక్షन्ति గోపాः అభిరక్షन्तीत्यభిరక్షन्ति గోపా ఇతి గోపాः ఆత్మానం తే ते మనసా మనసారాత్ ఆరాతజానా అజానామవః అవో దివా దివా పతయంతం పతయంతం పతంగం పతంగమితి పతంగం శిరో అపశ్యం అపశ్యం పథిభిः పథిభిः సుగేభిः పథిభిరితి పథిభిः సుగేభిరరేణుభిः సుగేభిరితి సుగేభిः రేణుభిర్జేహమానం రేణుభిరిత్యరేణుభిः జేహమానం పతత్రీ పతత్రీతి పతత్రీ అత్రా తే తే రూపం రూపముత్తమం ఉత్తమమపశ్యం ఉత్తమమిత్యుత్తమం అపశ్యం. जिगीषमाणम् जिगीषमाणमिषः इष आपदे पदे गोः गोरिति गोः यदा ते ते मर्तः मर्तो अनु अनुभोगम् भोगमानट् आनडात् आदित् इन्द्रसिष्ठः वसिष्ठ ओषधीः ओषधीरजीगः अजीगरित्यजीगः अनुत्वा भारतः रथो अनु अनुमर्यः मर्यो अर्वन् अर्वन्ननु अनुगावः गावोऽनु अनुभगः भगः कनीना कनीनामिति कनीनाम् व्रातासः रासस्तव तव सख्यम् सख्यमीयुः युरनु अनुदेवाः देवाममिरे ममिरे वीर्यम् वीर्यन्ते तयति ते हिरण्यशृङ्गो यः हिरण्यशृङ्ग इति हिरण्याशृङ्गः अयो अस्य अस्य पादाः पादा मनोजवाः मनोजवा अवरः मनोजवा इति मनः जवाः अवर इन्द्रः इन्द्र आसीत् आसीदित्यासीत् देवा इत् इदस्य अस्य हविरद्यम् हविरद्यमायन् हविरद्यमिति हविः अद्यम् आयनुयः यो अर्वन्तम् अर्वन्तम् प्रथमः प्रथमो अध्यतिष्ठत् अध्यतिष्ठदित्यधि अतिष्ठत् ईर्मान्तासः अन्तास इतीर्मा अन्तासः सिलिकमध्यमासः सम् सिलिकमध्यमास इति सिलिका मध्यमासः सगो शोरणासः शोरणासो दिव्यासः दिव्यासो अत्याः अत्या इत्यत्याः तमोसा इव श्रेणिषः श्रेणिशो यतन्ते श्रेणिष इति श्रेणीषः यतन्ते यत् आक्षिषुः आक्षिषुर्दिव्यम् दिव्यमज्मम् अज्ममश्वाः अश्वा इत्यश्वाः तव शरीरम् शरीरम् पतयिष्णु पतयिष्ण्वर्वन् तव तव चित्तम् चित्तम् वातः वात इव ध्रजीमान् ध्रजीमानिति ध्रजीमान् शृङ्गाणि शृङ्गाणि विष्ठिता पुरुत्रा विष्ठितेति विस्थिता अरण्येषु अरण्येषु पुरुत्रा अरण्येषु जर्भुराणा यत्पुराणा चरन्ति चरन्तीति चरन्ति उपप्रागात् राक्षसनम् शसनं वाजी वाज्यर्वा देवद्री च देवद्री च मनसा देवद्री चेति देवाद्री च मनसा दीध्यानः ध्यान इति दीध्यानः अजः पुरः नीयते नीयते नाभिः नाभिरस्य अस्यानो पश्चात् पश्चात् कवयः कवयो यन्ति यन्ति रेभाः रेभा इति रेभाः उपप्रागात् प्रागात् परमम् परमं यत् यत् सधस्थम् सधस्थमर्वान् सधस्थमिति सधास्थम् अर्वागुं अच्छा अच्छा पितरम् पितरं मातरं मातरम् च चेति च अद्या देवान् देवान् जुष्टतमः जुष्टतमो हि जुष्टतम इति जुष्टातमः निगम्याः अथा अथा आशास्ते शास्ते दाशुषे दाशुषे वार्याणि वार्याणीति वार्याणि मानः नो मित्रः मित्रो वरुणः वरुणो अर्यमा अर्यमायुः आयुरिन्द्रः इन्द्रर्भुक्षाः भुक्षा मरुतः भुक्षा इत्युर्भुक्षाः मरुतः परि परिख्यन् ख्यन्निति ख्यन् यद्वाजिनः वाजिनो देवजातस्य देवजातस्य सप्तेः देवजातस्येति देवाजातस्य सप्तेः प्रवक्ष्यामः वक्ष्यामो विदथे वक्ष्याम इति प्रावक्ष्यामः विदथे वीर्याणि वीर्याणीति वीर्याणि यन्निर्णिजा निर्णिजारेक्णसा निर्णिजेति निः निजा रेक्णसा प्रावृतस्य प्रावृतस्य रातिम् भीता भीतां मुखतः मुखतो नयन्ति नयन्तीति नयन्ति सुप्राङ्गजः। सुप्राङ्गिति सुप्राङ् अजो मेम्यत् हेम्यद्विश्वरूपः विश्वरूप इन्द्रापूष्णोः विश्वरूप इति विश्वारूपः इन्द्रापूष्णोः प्रियम् इन्द्रापूष्णोरितीन्द्रापूष्णोः। पूष्णोः प्रियमपि अप्येति पाथः पाथ इति पाथः एषच्छागः छागः पुरः अश्वेन अश्वेन वाजिना वाजिना पूष्णः पूष्णो भागः भागो नीयते नीयते विश्वदेव्यः देव्य इति विश्वादेव्यः प्रियं यत् प्रियमित्यभिप्रियम् यत्पुरोणाशम् पुरोणाशमर्वता त्वष्टा सौश्रवसाय सौश्रवसाय जिन्वति जिन्वतीति जिन्वति यद्धविष्यम् भविष्यमृतुषः ऋषो देवयानम् ऋष इत्युर्तुषः देवयानन्द्रिः देवयानमिति देवायानम् त्रिर्मानुषाः मानुषाः परि पर्यश्वम् अश्वन्नयन्ति नयन्तीति नयन्ति अत्रा पूष्णः पूष्णः प्रथमः प्रथमो भागः भाग एति यज्ञम् यज्ञम् देवेभ्यः देवेभ्यः प्रतिवेदयन् विवेदयन्नजः प्रतिवेदयन्निति प्रतिवेदयन् अज इत्यजः होताध्वर्युः अध्वर्युरावयाः आयाग्निमिन्धः आवया इत्यावयाः अग्निमिन्धोऽग्रावग्राभः अग्निमिन्ध इत्यग्निम् इन्धः ग्रावग्राभ उता ग्रावग्राभ इति ग्रावाग्राभः षग्मुस्ता षग्मुस्तासु विप्रः विप्र इति सुविप्रः तेन यज्ञेन यज्ञेन स्वरम् कृतेन स्वरम् कृतेन स्विष्टेन स्वरम् कृतेनेति सु अरम् कृतेन स्विष्टेन वक्षणाः इष्टेनेति सु इष्टेन वक्षणा आपृणध्वम् वृणध्वमिति वृणध्वम् यूपव्रस्का उत यूपव्रस्का इति यूपव्रस्काः उत ये ये यूपवाहाः यूपवाहाश्चशालम् यूपवाहा इति यूपवाहाः शशालम् ये ये अश्वयूपाय अश्वयूपाय तक्षति अश्वयूपायेत्यश्वयूपाय तक्षतीति तक्षति ये च चार्वते पर्वते पचनम् वचनगुं सम्भरन्ति सम्भरन्त्युतो सम्भरन्तीति सम्भरन्ति उतो तेषाम् युतो इत्युतो तेषामभिगूर्तिः अभिगूर्तिर्नः अभिगूर्तिरित्यभिगूर्तिः न इन्वतु इन्वत्विति इन्वतु उपप्रागात् प्रागात् सुमत् सुमन्मे सुमदिति सुमत् मेधायी धायि मन्मा देवानाम् देवानामाशाः आशा उपा वीतपृष्ठः वीतपृष्ठ इति वीतापृष्ठः वेनम् एनं विप्राः विप्रा ऋषयः ऋषयो मदन्ति मदन्ति देवानाम् देवानाम् पुष्टे पुष्टे चक्रमा चक्रमा सुबन्धुम् सुबन्धुमिति सुबन्धुम् यद्वाजिनः वाजिनो दामा दामसन्दानम् सन्दानमर्वतः सन्दानमिति सन्दानम् अर्वतो या शीर्षण्या शीर्षण्या दशना शना रज्जुः रज्जुरस्य अस्येत्यस्य यद्वा अस्य प्रभृतम् प्रभृतमास्ये प्रभृतमिति प्राभृतम् आस्ये तृणम् तृणमो सर्वा सर्वता ते ते अपि अपि देवेषु देवेष्वस्तु अस्त्वित्यस्तु यदश्वस्य अश्वस्य क्रमिषः क्रमिषो मक्षिका मक्षिकाश आशयत् यद्वा स्वरौ स्वरौ स्वधितौ स्वधितौ रिप्तम् स्वधिताविति स्वाधितौ रिप्तमस्ति अस्तीत्यस्ति यद्धस्तयोः हस्तयोः शमितुः शमितुर्यत् यन्नखेषु नखेषु सर्वा सर्वा ता ते ते अपि देवेषु देवेष्वस्तु अस्त्वित्यस्तु यदूपध्यम् भूवध्यमुदरस्य पुनरस्यापवाति पवाति यः पवातीत्यपावाति य आमस्य आमस्य क्रमिषः क्रमिषो गन्धः गन्धो अस्ति अस्तीत्यस्ति सुकृता तत् सुकृतेति सुकृता शमितारः शमितारः कृण्वन्तु कृण्वन्तूता मेधम् मेधगो श्रुतपाकम् श्रुतपाकम् पचन्तु श्रुतपाकमिति श्रुतापाकम् पचन्त्विति पचन्तु यत्ते ते गात्रात्। गात्रादग्निना अग्निना पच्यमानात् पश्यमानादभि अभिशूलम् शूलम् निहतस्य निहतस्यावधावति निहतस्येति निहतस्य धावतीत्यवा धावति मा तत् भूम्या भूम्यामा आश्रिषन् श्रिषन्मा तृणेषु तृणेषु देवेभ्यः देवेभ्यस्तत् तदुषद्भ्यः उषद्भ्यो रातम् उषद्भ्य इत्युषद्भ्यः रातमस्तु अस्त्वित्यस्तु ये वाजिनम् वाजिनम् परिपश्यन्ति परिपश्यन्ति पक्वम् परिपश्यन्तीति परिपश्यन्ति पक्वं ये ईमाहुः माहुः आहुः सुरभिः सुरभिर्निः निरुहरा हरेति इतीतीति ये च चार्वतः मागुंसभिक्षा मागुंसभिक्षामुपासते मागुंसभिक्षामिति मागुंसा भिक्षा उपासत उतो उपासत इत्युपा आसते उतो तेषाम् उतो इत्युतो तेषामभिगूर्तिः अभिगूर्तिर्नः अभिगूर्तिरित्यभिगूर्तिः इन्वतु इन्वत्विति इन्वतु यन्नीक्षणम् ईक्षणम् मागुस्पचन्याः पुष्पचन्या उखायाः उखायाया पात्राणि पात्राणि यूष्णः यूष्ण आसेचनानि आसेचनानीत्यासेचनानि ऊष्मण्या पिधाना विधानाचरोणा पिधानेत्यपि धाना रोणामङ्गाः सूनाः रोणाः परि परिभूषन्ति भूषन्त्यश्वम् अश्वमित्यश्वम् निक्रमणम् निषदनम् निक्रमणमिति निक्रमणम् निषदनम् विवर्तनम् निषदनमिति निसदनम् विवर्तनम् यत् विवर्तनमिति विवर्तनम् यच्च षड्बीषम् पड्बीशमर्वतः अर्वत इत्यर्वतः यच्च पपौ पपौ यत् यच्च जघासिम् घासिम् जघासा जघास सर्वा सर्वाता ते अपि अपि देवेषु देवेष्वस्तु अस्मित्यस्तु त्वा अग्निः अग्निर्ध्वनयित् धूमगन्धिः धूमगन्धिर्मा धूमगन्धिरिति धूमागन्धिः मोखा भ्राजन्ति भ्राजन्त्यभि अभिलिक्ता जघ्रिः जघ्रिरिति जघ्रिः इष्टं वीतम् वीतमभिगूर्तम् अभिगूर्तम् वषत्कृतम् अभिगूर्तमित्यभिगूर्तम् वषत्कृतम् तम् वषट्कृतमिति वषट् कृतम् तम् देवासः देवासः प्रति गृह्णन्ति गृह्णन्त्यश्वम् अश्वमित्यश्वम् यदश्वाय अश्वाय वासः वास उपस्तृणन्ति उपस्तृणन्त्यधिवासम् उपस्तृणन्तीत्युपस्तृणन्ति अधिवासं या अधिवासमित्यधिवासम् या हिरण्यानि हिरण्यान्यस्मै अस्मा इत्यस्मै सन्दानमर्वन्तम् सन्दानमिति सन्दानम् अर्वन्तम् बड्बीशम् पड्वीशम् प्रिया प्रिया देवेषु देवेष्वा आयामयन्ति यामयन्तीति यामयन्ति यत्ते सादे सादे महसा महसा शूकृतस्य शूकृतस्य पार्ष्णिया शूकृतस्येति शूकृतस्य पार्ष्णिया वा कषया कषया वा तुतोदा तुतोदेति तुतोदा चेवा हता हविषः हविषो अध्वरेषु हरेषु सर्वा सर्वाता ते ते ब्रह्मणा ब्रह्मणा सूदयामि सूदयामीति सूदयामि चतुस्त्रिंशद्वाजिनः चतुस्त्रिंशदिति चतुः त्रिंशत् वाजिनो देवबन्धोः देवबन्धोर्वङ्ग्रीः देवबन्धोरिति देवाबन्धोः वङ्ग्रीरश्वस्य अश्वस्य स्वधितिः स्वधितिः स्वधितिरिति स्वाधितिः समेति एतीत्येति छिद्रा गात्रा गात्रा वयुना अयुना कृणोत कृणोत परुष्परुः परुष्परुरनुघुष्य परुष्परुरिति परुः परुः अनुघुष्यावि अनुघुष्येत्यनुघुष्य विशस्ता शस्तेति शस्ता एकस्त्वष्टुः अष्टुरश्वस्य अश्वस्या विशस्ता विशस्ता द्वा विशस्ता। शस्तेति विशस्ता गायन्तारा भवतः भवतस्तथा भर्तुः ऋतुरित्यृतुः याते ते गात्राणां त्राणामृतुथा ऋथा कृणोमि ऋतुथेत्युतुथा कृणोमि ताता पिण्डानां पिण्डानातातेति ताता पिण्डानां प्रजुहोमि प्रायोम्यग्नौ अग्नावित्यग्नौ त्वा वातपतु प्रियः प्रिय आत्मा आत्मा पियन्तम् अपियन्तं मा पियन्तमित्यपीयन्तम् मा स्वधितिः स्वधितिस्तनुवः स्वधितिरिति स्वाधितिः तनुव आतिष्ठिपत् आतिष्ठिपत्ते ते माते वृध्नुः वृद्धुरविशस्ता विशस्तातिहाय विशस्तेत्यविशस्ता विहाय छिद्रा विहायेत्यतिहाय छिद्रा गात्राणि गात्राण्यसिना असिना मिथुकः करीतिकः वै वा उ वेतत् एतन्म्रियसे म्रियसे नारिष्यसि नारिष्यसि देवा देवागुं इत् देशी येषि पथिभिः पथिभिः सुगेभिः पथिभिरिति पथिभिः सुगेभिरिति सुगेभिः हरीते हरी इति हरी युञ्जा युञ्जा पृषति पृषति अभूता पृषति इति पृषति भूतामुपास्थाद्वाजी वाजी धुरी रासभस्य रासभस्येति रासभस्य सुगव्यन्नः सुगव्यमिति सुगव्यम् वाजी वाजी स्वश्वियम् स्वश्रियं पुंसः अश्वियमिति सु अश्वियम् पुंसः पुत्रान् पुत्रागुं उता विश्वापुषम् विश्वापुषगो रयिम् विश्वापुषमिति विश्वापुषम् रयिमिति रयिम् अनागास्त्वन्नः अनागास्त्वमित्यनागाः त्वम् नो अदितिः अदितिः कृणोतु कृणोतु क्षत्रम् क्षत्रम् नः नो अश्वः अश्वो वनता वनतागुं हविष्मान् हविष्मानिति हविष्मानो न विष्णु सजोषसा ना विष्णो इत्यग्ना विष्णो सजोषसेमाः जोषसेति सा जोषसा इमा वर्धन्तु वर्धन्तु वा गिरः गिर इति गिरः वाजेभिः वाजेभिरागतम् गतमिति गतम् वाजश्च शमे प्रसवः प्रसवश्च प्रसव इति प्रासवः शमे प्रयतिः प्रयतिश्च प्रयतिरिति प्रायतिः शमे प्रसिद्धिः प्रसिद्धिश्च प्रसिद्धिरिति प्रासिद्धिः शमे भीतिः भीतिश्च शमे क्रतुः क्रतुश्च शमे स्वरः स्वरश्च शमे श्लोकः श्लोकश्च शमे श्रावः श्रावश्च शमे श्रुतिः श्रुतिश्च शमे ज्योतिः ज्योतिश्च शमे सुवः सुवश्च शमे प्राणः प्राणश्च प्राण इति प्राणः शमे पानः पानश्च पान इत्यपानः शमे व्यानः व्यानश्च व्यान इति विअनः शमे सुः असुश्च शमे चित्तम् चित्तं च शमे आधीतम् आधीतम् च आधीतमित्याधीतं शमे वाक् वाक् च शमे मनः मनश्च शमे चक्षुः चक्षुश्च शमे श्रोत्रम् श्रोत्रं च शमे दक्षः दक्षश्च शमे बलम् बलं च शमे ओजः ओजश्च शमे सहः सहश्च शमे आयुः आयुश्च शमे जरा जरा च शमे आत्मा आत्मा च शमे तनूः तनूश्च शमे शर्म शर्म च शमे वर्म वर्म च शमे अङ्गानि अङ्गानि च शमे स्थानि स्थानि च शमे परोगुंषि परोगुंषि च शमे शरीराणि शरीराणि च शमे वैति मे इष्ठं च शमे आधिपत्यम् आधिपत्यं च आधिपत्यमित्याधिपत्यम् च मे मन्युः मन्युश्च मे धामः धामश्च मे मे महाश्च मे एम्भः अम्भश्च मे जेमा जेमा च मे महिमा महिमा च मे वरिमा वरिमा च मे प्रतिमा प्रतिमा च मे वर्ष्मा वर्ष्मा च मे द्राघुया राघुया च मे वृद्धं वृद्धं च मे वृद्धिः वृद्धिश्च मे सत्यं सत्यं च मे श्रद्धा श्रद्धा च श्रद्धेति श्रद्धा मे जगत् जगच्च मे धनं धनं च मे वशः वशश्च मे त्विषिः त्विषिश्च मे क्रीडा क्रीडा च मे मोदः मोदश्च मे जातं जातं च मे जनिष्यमाणं जनिष्यमाणं च मे सूक्तं सूक्तं च सूक्तमिति सूक्तं च मे सुकृतं सुकृतं च सुकृतमिति सुकृतं च मे वित्तं वित्तं च मे वेद्यं वेद्यं च मे भूतं भूतं च मे भविष्यत् भविष्यच्च मे सुखं सुखं च सुखमिति सुखं च मे सुपथं सुपथं च सुपथमिति सुपथं च मे अर्धम् अर्धं च मे अर्धिः अर्धिश्च मे क्लुप्तं क्लुप्तं च मे क्लृप्तिः क्लृप्तिश्च मे मतिः मतिश्च मे सुमतिः सुमतिश्च सुमतिरिति सुमतिः च मे इति मे शञ्च मे मयः यश्च च मे प्रियं प्रियं च मे कामः कामश्च काम इत्यनुकामः मे कामः कामश्च च मे सौमनसः सौमनसश्च मे भद्रं भद्रं च मे श्रेयः श्रेयश्च मे वस्यः यश्च मे यशः यशश्च मे भगः भगश्च च मे द्रविणं द्रविणं च मे यन्ता यन्ता च मे धर्ता धर्ता च मे क्षेमः क्षेमश्च मे धृतिः धृतिश्च मे विश्वं विश्वं च मे महः महश्च मे संवित् संविच्च संविदिति संवित् मे ज्ञात्रं ज्ञात्रं च मे सूः सूश्च मे प्रसूः प्रसूश्च प्रसूरिति प्रासूः मे सीरं सीरं च मे लयः लयश्च मे अमृतम् अमृतं च मे अमृतम् अमृतं च मे यक्ष्मं यक्ष्मं च मे नामयत् नामयच्च मे जीवातुः जीवातुश्च मे दीर्घायुत्वं दीर्घायुत्वं च दीर्घायुत्वमिति दीर्घायुत्वं च मे अनमित्रम् अनमित्रं च मे अभयम् अभयं च मे सुखं सुखं च सुखमिति सुखं च मे शयनं शयनं च मे सूषा सूषा च सूषेति सूषा मे सुदिनं सुदिनं च सुदिनमिति सुदिनं च मे इति मे सूर्च च मे सूनृता सूनृता च मे पयः पयश्च च मे रसः रसश्च मे घृतं घृतं च मे मधु मधु च मे सग्धिः सग्धिश्च च मे सपीतिः सपीतिश्च पीतिरिति सा पीतिः च मे कृषिः कृषिश्च मे वृष्टिः वृष्टिश्च च मे जैत्रं जैत्रं च मे मौद्भिद्यम् औद्भिद्यं च औद्भिद्यमित्यौद्भिद्यं च मे रयिः रयिश्च च मे रायः रायश्च मे पुष्टं पुष्टं च मे पुष्टिः पुष्टिश्च मे विभु विभु च विभ्विति विभु मे प्रभु प्रभु च प्रभ्विति प्रभु च मे बहु बहु च मे भूयः भूयश्च मे पूर्णं पूर्णं च मे पूर्णतरं पूर्णतरं च पूर्णतरमिति पूर्णातरं च मे क्षितिः क्षितिश्च च मे भूयवाः भूयवाश्च च मे मेऽन्नम् अन्नं च मे क्षुत् अक्षुच्च च मे व्रीहयः व्रीहयश्च मे यवाः यवाश्च च मे माषाः आशाश्च मे तिलाः तिलाश्च च मे मुद्गाः मुद्गाश्च मे खल्वाः खल्वाश्च च मे गोधूमाः गोधूमाश्च। मे असुराश्च मे प्रियङ्गवः प्रियङ्गवश्च मे मेणवः प्रणवश्च मे श्यामाकाः श्यामाकाश्च मे नीवाराः निवाराश्च मे महिति मे च मे मृत्तिका मृत्तिका च मे गिरयः गिरयश्च मे पर्वताः पर्वताश्च मे सिकताः सिकताश्च मे वनस्पतयः वनस्पतयश्च मे हिरण्यं हिरण्यं च मे यः यश्च मे सीसं सीसं च मे त्रपुश्च त्रपुश्च मे श्यामं श्यामं च मे लोहं लोहं च मे अग्निः अग्निश्च मे आपः आपश्च मे दीर्घः दीर्घश्च मे ओषधयः ओषधयश्च मे कृष्णपक्ष्यं कृष्णपक्ष्यं च कृष्णपक्ष्यमिति कृष्णापक्ष्यं च मे कृष्णपक्ष्यं कृष्णपक्ष्यं च कृष्णपक्ष्यमित्यकृष्णापक्ष्यं च मे ग्राम्याः ग्राम्याश्च मे पशवः शवारण्याः अरण्याश्च यज्ञेन यज्ञेन कल्पन्तां कल्पन्तां वित्तं वित्तं च मे वित्तिः वित्तिश्च च मे भूतं भूतं च मे भूतिः भूतिश्च च मे वसु वसु च मे वसतिः सतिश्च च मे कर्म कर्म च मे शक्तिः शक्तिश्च च मे अर्थः अर्थश्च च मे महेमः हेमश्च च मे इतिः इतिश्च च मे गतिः गतिश्च च मे इति मे अग्निश्च च मे महेन्द्रः इन्द्रश्च च मे सोमः सोमश्च च मे महेन्द्रः इन्द्रश्च च मे सविता सविता च मे महेन्द्रः इन्द्रश्च च मे सरस्वती सरस्वती च मे महेन्द्रः इन्द्रश्च च मे उषा उषा च मे महेन्द्रः इन्द्रश्च च मे बृहस्पतिः बृहस्पतिश्च मे महेन्द्रः इन्द्रश्च च मे अश्विनौ मित्रश्च च मे महेन्द्रः इन्द्रश्च च मे वरुणः वरुणश्च मे महेन्द्रः इन्द्रश्च च मे त्वष्टा त्वष्टा च मे महेन्द्रः इन्द्रश्च च मे धाता धाता च मे महेन्द्रः इन्द्रश्च च मे अश्विनौ अश्विनौ च मे महेन्द्रः इन्द्रश्च च मे अश्विनौ अश्विनौ च मे महेन्द्रः इन्द्रश्च मे मरुतः मरुतश्च मे महेन्द्रः इन्द्रश्च मे विश्वे च मे देवाः देवा इन्द्रः इन्द्रश्च मे पृथिवी पृथिवी च मे इन्द्रः इन्द्रश्च मे अन्तरिक्षम् अन्तरिक्षं च मे इन्द्रः इन्द्रश्च मे द्यौश्च मे इन्द्रः इन्द्रश्च मे दिशः दिशश्च मे इन्द्रः इन्द्रश्च मे मूर्धा मूर्धा च मे इन्द्रः इन्द्रश्च मे प्रजापतिः प्रजापतिश्च प्रजापतिरिति प्रजापतिः मे इन्द्रः इन्द्रश्च मे इति मे अंशुश्च मे रश्मिः रश्मिश्च मे वेदाभ्यः आभ्यश्च मे अधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः मे उपागुंशुः उपागुंशुश्च उपागुंशुरित्युपागुंशुः मे अन्तर्यामः अन्तर्यामश्च अन्तर्याम इत्यन्तः यामः मे इन्द्रवायवः इन्द्रवायवश्च इन्द्रवायव इत्यैन्द्रावायवः मे मैत्रावरुणः मैत्रावरुणश्च मैत्रावरुण इति मैत्रावरुणः मे आश्विनः आश्विनश्च मे प्रतिप्रस्थानः प्रस्थानश्च प्रस्थान इति प्रतिप्रस्थानः मे शुक्रः शुक्रश्च मे मन्थी मन्थी च मे आग्रयणः आग्रयणश्च। वैश्वदेवः वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः ध्रुवः ध्रुवश्च मे वैश्वानरः वैश्वानरश्च मे ऋतुग्रहाः ऋतुग्रहाश्च ऋतुग्रहा इत्युर्तुग्रहाः मे ग्राह्याः ग्राह्याश्च ग्राह्या इत्यतिग्राह्याः मे ऐन्द्राग्नः इन्द्राग्नश्च ऐन्द्राग्न इत्यैन्द्राग्नः मे वैश्वदेवः वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः मे मरुत्वतीयाः मरुत्वतीयाश्च मे माहेन्द्रः माहेन्द्रश्च माहेन्द्र इति माहा इन्द्रः मे आदित्यः आदित्यश्च मे सावित्रः सावित्रश्च मे सारस्वतः सारस्वतश्च मे पौष्णः पौष्णश्च मे पात्नीवतः पात्नीवतश्च पात्नीवत इति पात्नीवतः मे हारियोजनः हारियोजनश्च हारियोजन इति हारियोजनः मे इति मे भीमश्च मे बर्हिः बर्हिश्च मे वेदिः वेदिश्च मे धिष्णियाः श्रियाश्च मे सृजः सृजश्च मे चमसाः मसाश्च मे ग्रावाणः रावणश्च मे स्वरवः सरवश्च मे उपरवाः परवाश्च परवा इत्युपारवाः मे धिषवणे धिषवणे च धिषवणे इत्यधि सवने मे द्रोणकलशः द्रोणकलशश्च द्रोणकलश इति द्रोणाकलशः मे वायव्यानि वायव्यानि च मे भूतभृत् भूतभृच्च भूतभृदिति भूताभृत् मे माधवनीयः माधवनीयश्च माधवनीय इत्याधवनीयः मे आग्नीध्रम् आग्नीध्रम् च आग्नीध्रमित्याग्नीध्रम् मे हविर्धानम् हविर्धानम् च हविर्धानमिति हविः धानम् मे गृहाः गृहाश्च मे सदः सदश्च मे पुरोडाशाः पुरोडाशाश्च मे पचताः पचताश्च मे अभृथः अभृथश्च अभृथ इत्यवाभृथः मे स्वगाकारः स्वगाकारश्च स्वगाकार इति स्वगाकारः मे म इति मे अग्निश्च मे धर्मः धर्मश्च मे अर्कः अर्कश्च मे सूर्यः सूर्यश्च मे प्राणः प्राणश्च प्राण इति प्राणः मे अश्वमेधः स्वमेधश्च अश्वमेध इत्यश्वमेधः मे पृथिवी पृथिवी च मे अदितिः अदितिश्च मे अदितिः दितिश्च मे द्यौः द्यौश्च मे शक्वरी शक्वरीरङ्गुलयः अङ्गुलयो दिशः दिशश्च मे यज्ञेन यज्ञेन कल्पन्ताम् पन्तामृग च मे साम साम च मे स्तोमः स्तोमश्च मे यजुः यजुश्च मे दीक्षा दीक्षा च मे तपः तपश्च मे ऋतुः ऋतुश्च मे व्रतं व्रतं च मे होरात्रयोः रात्रयोर्वृष्ट्या होरात्रयोरित्यः रात्रयोः वृष्ट्या बृहद्रथन्तरे रथन्तरे च रथन्तरे इति बृहत् रथन्तरे यज्ञेन यज्ञेन कल्पेताम् कल्पेतामिति कल्पेताश्च ताश्च मे वत्साश्च वत्साश्च मे त्र्यभिः त्र्यविश्च त्र्यभिरिति त्र्यभिः मे त्र्यवी। अवी च यवीति त्री अवी नित्यवाच्च वाडिति दित्या वाडित्यौही यौही च मे पञ्चाभिः पञ्चाभिश्च पञ्चाभिरिति पञ्चाभिः मे पञ्चावी पञ्चावी च पञ्चावीति पञ्चावी मे त्रिवत्सः वत्सश्च वत्स इति त्रिवत्सः मे त्रिवत्सा त्रिवत्सा च वत्सेति त्रिवत्सा मे तुर्यवाड् तुर्यवाट् च तुर्यवाडिति तुर्यावाड् मे तुर्यौही यौही च मे पष्ठवाच्च पष्ठवाच्च पष्ठवादिति पष्ठावाच् मे पष्ठौही पष्ठौही च मे औक्षा उक्षा च मे वशा वशा च मे वृषभः वृषभश्च मे वेहत् वेहच्च मे नड्वान् नड्वान् च मे धेनुः धेनुश्च मे आयुः आयुर्यज्ञेन यज्ञेन कल्पताम् कल्पतां प्राणः प्राणो यज्ञेन प्राण इति प्राणः यज्ञेन कल्पताम् कल्पतामपानः प्राणो यज्ञेन अपान इत्यपानः यज्ञेन कल्पताम् कल्पतां व्यानः प्राणो यज्ञेन व्यान इति वि अनः यज्ञेन कल्पताम् कल्पतां चक्षुः चक्षुर्यज्ञेन यज्ञेन कल्पता कल्पतागुश्रोत्रम् श्रोत्रं यज्ञेन यज्ञेन कल्पताम् कल्पतां मनः मनो यज्ञेन यज्ञेन कल्पता कल्पताम् वाग् यज्ञेन यज्ञेन कल्पताम् कल्पतामात्मा आत्मा यज्ञेन यज्ञेन कल्पता कल्पताम् यज्ञः यज्ञो यज्ञेन यज्ञेन कल्पताम् कल्पतामिति कल्पता एका च मे तिस्रः तिस्रश्च मे पञ्च पञ्च च मे सप्त सप्त च मे नव नव च मे 11 11 च मे 13 13 च त्रयोदशेऽधित्रयः दश मे 15 15 च पञ्चदशेऽधि 15 मे 17 17 च सप्तदशेति 17 मे 19 19 च नवदशेति 19 मे 21 21 एकविंशतिरित्येकाविंशतिः 23 त्रयोविंशतिश्च त्रयोविंशतिरिति त्रयः विंशतिः मे 25 25 25 मे 27 27 27 27 मे 29 29 29 29 मे 31 31 31 मे 33 33 33 त्रयः 30 मे चतस्रः सहस्रश्च मे अष्टौ अष्टौ च मे 12 12 च मे 16 16 च मे 20 विंशतिश्च मे 24 चतुर्विंशतिश्च 24 च मे 28 अष्टाविंशतिश्च 28 च मे 32 द्वात्रिंशच्च मे 36 36 36 36 मे 40 40 मे 44 चतुश्चत्वारिंशच्च 44 44 च मे 48 48 48 च मे वाजः राजश्च प्रसवः प्रसवश्च प्रसव इति प्रासवः चापिजः पिजश्च पिज इत्यपीजः क्रतुः क्रतुश्च सुवः सुवश्च मूर्धा मूर्धा च यष्णियः यष्णियश्च यष्णिय इति वि अश्नियः आन्त्यायनः आन्त्यायनश्च आन्त्यः अन्त्यश्च भुवनः भुवनश्च भुवनः भुवनश्च चाधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः। च राजो नः सप्त प्रदिशः प्रदिशश्चतस्रः प्रदिश इति प्रादिशः चतस्रो वा परावतः परावत इति परावतः राजो नः विश्वैः विश्वैर्देवैः देवैर्धनसातौ धनसाताविह धनसाताविति धनासातौ इहावतु अत्वित्यवतु विश्वे अद्य मरुतः मरुतो विश्वे विश्व ऊती ऊती विश्वे विश्वे भवन्तु भवन्वग्नयः समिद्धाः समिद्धा इति संमिद्धाः श्रेणः नो देवाः देवा अवसा अवसा आगमन्तु गमन्तु विश्वम् विश्वमस्तु अस्तु द्रविणम् द्रविणम् वाजः राजो अस्मे अस्मे इत्यस्मे राजस्य प्रसवम् प्रसवम् देवाः प्रसवमिति प्रासवम् देवारथैः रथैर्याता याता हिरण्ययैः हिरण्ययैरिति हिरण्ययैः अग्निरिन्द्रः इन्द्रो बृहस्पतिः बृहस्पतिर्मरुतः मरुतः सोमपीतये सोमपीतय इति सोमापीतये वाजे वाजेवता वाजे वाज इति वाजे वाजे अवतवाजिनः वाजिनो नः नो धनेषु धनेषु विप्राः परामृताः कृतारतज्ञाः कृतज्ञा इत्यृताज्ञाः अस्य मध्वः पिबता मादयध्वम् मादयध्वम् दृप्ताः याता पथिभिः पथिभिर्देवयानैः पथिभिरिति पथिभिः देवयानैरिति देवायानैः वायः पुरस्तात् पुरस्तादुता मध्यतः यतो नः नो वाजः वाजो देवान् देवागुं ऋतुभिः ऋतुभिः कल्पयाति ऋतुभिरित्यृतुभिः कल्पयातीति कल्पयाति वायस्य हि प्रसवः प्रसवो नन्नमीति सव इति प्रासवः नन्नमीति विश्वाः विश्वा आशाः आशा वाजपतिः वाजपतिर्भवेयम् वाजपतिरिति वाजापतिः भवेयमिति भवेयम् वयः पृथिव्याः पृथिव्याम् पयः ओषधीषु ओषधीषु पयः पयो दिवि दिव्यन्तरिक्षे अन्तरिक्षे पयः पयोधा धामिति धा पयस्वतीः प्रदिशः प्रदिशः सन्तु प्रदिश इति प्रादिशः सन्तु मह्यम् मह्यमिति मह्यम् सम्मासृजामि सृजामि पयसा पयसा घृतेन घृतेन सम्मासृजामि सम्मासृजामि सृजाम्यपः ओषधीभिः ओषधीभिरित्योषधीभिः सोऽहम् अहं वाजम् वाजगुं सनेयम् सनेयमग्ने अग्न इत्यग्ने ओषासा समनसा मनसा विरूपे समनसेति सा मनसा विरूपे धापयेते रूपे इति विरूपे धापयेते शिशुम् धापयेते इति धापयेते शिशुमेकम् एकगो समीची समीचीति समीची वाक्षामा क्षामा रुक्मः रुक्मो अन्तः अन्तर्वीभाति भाति देवाः देवा अग्निम् अग्निम् धारयन् धारयन् द्रविणोदाः द्रविणोदा इति द्रविणः दाः समुद्रोऽसि नभस्वान् भस्वानार्द्रदानुः आर्द्रदानुः शम्भुः आर्द्रदानुरित्यार्द्रादानुः शम्भोर्मयो भूः शम्भोरिति शम्भोः यो भूरभि मयो भूरिति मयः भूः पाहि पाहि स्वाहा स्वाहा मारुतः मारुतोऽसि मरुता मरुताङ्गणः गणः शम्भोः शम्भोर्मयो भूः शम्भोरिति शम्भोः यो भूरभि यो भूरिति मयः भूः पाहि पाहि स्वाहा स्वाहा वस्युः वस्युरसि युवस्वान् शम्भुः शम्भोर्मयो भूः शम्भोरिति शम्भुः यो भूरभि यो भूरिति मयः भूः पाहि स्वाहा स्वाहेति स्वाहा शफसाभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभ। कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ।